नमस्काराः सुधीयः। विगते पाठे घटचेष्टायाम् इति धातोः रूपाणि उक्तानि, किंच धातोः मित्वफलमपि उक्तम्। वक्ष्यमाणेन घटादयो मितः इति गणसूत्रेण घटादयः धातवः मित्संज्ञकाः सन्ति। मित्वस्य फलं किमस्ति इत्यपि उक्तम्। मितां ह्रस्वः इति सूत्रेण णौ परे उपधाया ह्रस्वादेशः। किंच चिण्णमुलोर्दीर्घोऽन्यतरस्याम् इति सूत्रेण चिण् परे णौ तथा णमुल् परे णौ परतः उपधायाः पाक्षिकः दीर्घादेशः। यथा णिचि घट धातोर्णिचि णिचः णित्वात् उपधा वृद्धौ घाट इति रूपे तत्र मितां ह्रस्वः इत्यनेन धातोः मित्वात् मितां ह्रस्वः इति सूत्रेण उपधा आकारस्य उपधाभूतस्य आकारस्य ह्रस्वादेशो भवति। तर्हि घटि इति धातुः जायते। तस्मात् धातोः लडादिषु लकारेषु घटयति इत्यादीनि रूपाणि भवन्ति। एतत्तु मितां ह्रस्वः इति ह्रस्वस्य प्रयोगः। तथैव चिन् परे णिचि लुङि लकारे किंच णमुलि कृति प्रत्यये परतः उपधाभूतस्य ह्रस्वस्य अकारस्य विकल्पेन दीर्घादेशो भवति। पाक्षिकः दीर्घादेशः। अतः अघटि अघाटि इति रूपद्वयं भवति। अनन्तस्य घटि धातोः लुङि अघटि अघाटि इति कर्मणि प्रत्यये रूपे भवतः। तथैव णमुलि प्रत्यये दीर्घादेश पक्षे घाटं घाटं दीर्घादेशाभावे घटं घटं तत्र नित्य वीप्सयोः इत्यनेन वीप्सायां द्वित्वं भवति, द्विः प्रयोगो भवति। एतानि फलानि दर्शितानि मित्वस्य। अग्रे अत्र ग्रन्थे काचन पंक्तिः अस्ति, सा वाच्या व्याख्येया च। कथं तर्हि कमलवनोद्घाटनं कुर्वते ये प्रविघाटयिता समुत्पतन् हरिदश्वः कमलाकरानिव इत्यादि प्रश्नः अस्ति। प्रश्नः अयमस्ति यद् घटधातुः मित् वर्तते। मित्वात् णौ परतः उपधायाः ह्रस्वो भवति। यथा विघटयति इत्यत्र ह्रस्वादेशो जातः, तथैव कमलवनोद्घाटनम् उद्घाटनम् इत्यत्र कथं न जातः। विघटयति इव अत्रापि ह्रस्वे कृते कमलवनोद्घटनम् एतादृशेन प्रयोगेण भाव्यम्। कः प्रयोगः उचितः? कमलवनोद्घटनम्। किन्तु कविना कमलवनोद्घाटनम् इति प्रयोगः कृतः। तत्र ह्रस्वः कथं न जातः इति प्रश्नः। एवमेव प्रविघाटयिता इत्युदाहरणे घाटयिता प्र इति उपसर्गः वि इति उपसर्गः घाटयिता इति रूपं वर्तते। घाटि इति णन्तस्य धातोः रुटि लकारे वा त्रिचि प्रत्यये वा उभयत्रापि अयं प्रयोगः भवितुम् अर्हति। घाटयिता घाटयितारौ घाटयितारः त्रिजन्तस्य पुल्लिङ्गे।
तत्रापि घटयिता इति प्रयोगेन भाव्यं प्रविघटयिता कथं घाटयिता इति तत्र ह्रस्वादेशः कथं न जायते इति प्रश्नकर्तुः आशयो वर्तते। प्रश्नः अवगतः। घट धातुः मित वर्तते तस्य फलं मितां ह्रस्वः इति णौ परे उपधायाः ह्रस्वादेशो भवति यथा घटयति विघटयति इति प्रयोगौ उदाहृतौ तथैव कमलवनोद्घाटनम् इत्यत्र उत इति उपसर्ग पूर्वकस्य घाटनम् इति प्रयोगस्य उपधायाः ह्रस्वः कथं न जातः णिचि परे तथैव प्रविघाटयिता इत्यत्रापि णिचि परे उपधा ह्रस्वः कथं न जातः। तस्य प्रश्नस्य अग्रे उत्तरं दीयते ग्रन्थकारेण। उच्यते शृणु समाधानं श्रूयताम्। किं समाधानं? घट संघाते इति चौरादिकस्य इदम्। अत्र भ्वादौ घटचेष्टायाम् इति धातुः वर्तते। सोऽयं धातुः मित अस्ति। अस्य धातोः णिचि परे उपधायाः ह्रस्वो भवति। परन्तु चुरादिगणे घट संघाते इति धातुः पठितो वर्तते। तस्य प्रयोगः अस्ति उद्घाटनं प्रविघाटयिता इति। अस्य नास्ति। अयं धातुः मित अस्ति, स मित नास्ति। चुरादिगणे यः पठितो धातुः वर्तते घट संघाते स नास्ति मित। अतः तस्य उपधायाः णौ परे ह्रस्वादेशो न भवति, अपितु घट धातोर्णिचि णिचाणित्वात् उपधायाः वृद्धौ अकारस्य आकारे घाटि इति ण्यन्तो धातुः भवति। तस्य घाटयति इत्यादीनि रूपाणि भवन्ति। तस्यैव धातोः युटि प्रत्यये उद्घाटनम् इति प्रयोगः। युटि लकारे वा त्र्यन्तस्य वा पुल्लिङ्गे प्रविघाटयिता इति प्रयोगः अस्ति। अतः तत्र ह्रस्वस्य आशंका नास्ति। जातं समाधानम्। पुनः प्रश्नः उपस्थाप्यते न च तस्यैव अर्थविशेषे मित्वार्थम् अनुवादोऽयम् इति वाच्यम्। प्रश्नः अस्ति यः घट संघाते इति धातुः चुरादौ वर्तते स एव धातुः अत्रापि अस्ति। घट चेष्टायाम् इति धातुः स एव। तत्र पाठः अस्ति संघाते अर्थे, अत्र पाठः अस्ति चेष्टायाम् अर्थे। तर्हि प्रश्नः कर्तुं शक्यते भवद्भिः यत्र यद् धातवः अनेकार्थाः भवन्ति। यदि घट संघाते इति धातुः पठितः अस्ति तस्य संघातः अपि अर्थः भवितुम् अर्हति, चेष्टा अपि अर्थः भवितुम् अर्हति। क्वचित् प्रयोगानुरोधेन, क्वचित् आभ्याम् अर्थाभ्यां भिन्नः अपि कश्चन अर्थः भवितुम् अर्हति। तर्हि तस्य धातोः एव अत्र प्रयोगः किमर्थः? तत्र उच्यते अर्थविशेषे मित्वार्थम् अयम् अनुवादः। तस्यैव चुरादिगण पठितस्य घट संघाते इति धातोः अयं धातुः घट चेष्टायाम् इति भ्वादौ अनुवादः वर्तते। न तु अयं धातु विशेषः पृथक् धातुः वर्तते। तर्हि अत्र पाठः किमर्थः? उच्यते अर्थविशेषे मित्वार्थम्। स एव धातुः अर्थविशेषे चेष्टायाम् अर्थे मित भवति, अन्येषु अर्थेषु मित न भवति। अतः अयं धातुः पृथक् नास्ति, धात्वन्तरं नास्ति। एवमपि वक्तुं शक्यते। तस्य समाधानार्थं पूर्वं प्रश्नः उत्थापितः, अनन्तरं
अस्य समाधानं वक्ष्यते। न च तस्यैव अर्थविशेषे मित्वार्थम् अनुवादोऽयम् इति वाच्यं नान्ये मितो हेतौ इति निषेधात्। चुरादिगणे गणसूत्रम् अस्ति नान्ये मितो मितः अहेतौ इति छेदः। अन्ये मितो न कुत्र अहेतौ। एकः अणिच हेतौ भवति हेतुमति च इति सूत्रेण। एकः अणिच स्वार्थे भवति चुरादिभ्यो णिच सत्यापपास रूप बीण तूल श्लोक शना लोम त्वच वर्म वर्ण चूर्ण चुरादिभ्यो णिच। अनेन सूत्रेण चुरादिभ्यः यः णिच भवति स स्वार्थे भवति तस्य अर्थ विशेषो नास्ति। स्वं प्रकृतिः तस्यैव अर्थः स्वार्थः। यह अर्थः प्रकृतेः भवति प्रकृतिभूतस्य धातोः स एव अर्थः णिचः प्रत्ययस्यापि भवति। धातोः अर्थात् पृथक् तस्य कश्चन अर्थो न भवति। अत्र उच्यते अहेतौ न हेतुः अहेतुः तस्मिन् अहेतौ अर्थात् हेतु भिन्ने अर्थे अर्थात् स्वार्थे विहितः यह णिच तस्मिन् णिचि परे स्वार्थिके णिचि परे अन्ये मितो न। अन्ये अन्ये के ज्ञपादि पंचक व्यतिरिक्ताः ज्ञप मिच्च इति धातुः तदनन्तरं पंच धातवः अन्ये एवं च आहत्य षड् धातवो भवन्ति। ज्ञपादयः इत्यत्र ज्ञपः आदिः येषां ते ज्ञपादयः इति अतद्गुण संविज्ञानो बहुव्रीहिः। अतः ज्ञप धातुः एकः तदनन्तरं पंच अन्ये धातवः एवं च आहत्य षड् धातवो भवन्ति ज्ञपमिच्च इत्यारभ्य चिय चैने इति पर्यन्तम्। एते षड् धातवः एव स्वार्थिके णिचि परतः मितो भवन्ति न अन्ये। स्वार्थिके णिचि परतः ज्ञपादि पंचक व्यतिरिक्ता अन्ये इत्यस्य अर्थः अन्ये के ज्ञपादि पंचक व्यतिरिक्ताः ते मितो न भवन्ति। अयं घट संघाते इति यो धातुः चुरादौ पठितः स ज्ञपादि पंचक व्यतिरिक्तः अस्ति। तस्मात् कारणात् स धातुः मित नास्ति कस्मिन्नपि अर्थे नास्ति न चेष्टायाम् अर्थे न संघाते अर्थे न वा अन्यस्मिन् कस्मिंश्चित् अर्थे। अतः एवं न वक्तव्यं यत् तस्यैव धातोः अर्थ विशेषे मित्वार्थम् अयम् अनुवादः इति। नान्ये मितो हेतौ इति गणसूत्रेण स्वार्थिके णिचि परतः ज्ञपादि पंचक व्यतिरिक्ताः ये धातवः ते मितो न भवन्ति। तस्मात् कारणात् चुरादिगणे पठितः घट संघाते इति धातुः मित नास्ति। समाधानं जातं ग्रंथकृता नान्ये मितो हेतौ इति गणसूत्रस्य व्याख्यानम् अपि कृतं वर्तते। अहेतौ अर्थात् स्वार्थिके णिचि ज्ञपादि पंचक व्यतिरिक्ताः अन्ये इत्यस्य अर्थः। ज्ञपादि पंचक व्यतिरिक्ताः चुरादयो मितो न। एवं च घटचेष्टायां यः अत्र पठितः धातुः स एव मित अस्ति। चुरादौ यः घट संघाते इति धातुः स मित नास्ति। स्पष्टता संजाता अर्थः स्पष्टतया अवगतः काचन शंका तु न वर्तते किमपि प्रष्टव्यं तु नास्ति। स्यात् तर्हि प्रष्टव्यम्। अग्रे धातुरस्ति व्यथ भय संचलनयोः। व्यथ धातुः वर्तते भये अर्थे
संचलने च अर्थे। व्यथा शब्दस्य प्रयोगो भवति, व्यथा पीडा, तत्र भयमपि अस्ति, संचलनम् अपि अस्ति। मनसः संचलनं, पीडायां मनः व्यथितं भवति, चलति, संचलति, विचलति, उद्विग्नं भवति मनः। आत्मनेपदी धातुः अस्ति, अतः लटि लकारे प्रयोगाः भवन्ति। व्यथते, व्यथेते, व्यथन्ते, व्यथसे, व्यथेथे, व्यथद्वे, व्यथे, व्यथावहे, व्यथामहे। इदानीं लिटि रूपाणि वक्तव्यानि, तत्र प्रक्रियार्थं सूत्रमस्ति, तत् उपन्यस्यते। किं सूत्रमस्ति? व्यथो लिटि। व्यथो लिटि सूत्रे पदद्वयं वर्तते। व्यथः इति षष्ठ्येकवचनं, लिटि इति सप्तम्येकवचनम्। अत्र अनुवृत्तिरस्ति द्वयोः पदयोः। एकः अभ्यासस्य, अत्र लोपोऽभ्यासस्य इति सूत्रात् अभ्यासस्य इति पदम् अनुवर्तनीयम्। किंच संप्रसारणं, पूर्वम् आगतं सूत्रं द्युतिस्वाप्योः संप्रसारणं, तस्मात् सूत्रात् संप्रसारणम् इति पदस्य अनुवृत्तिरस्ति। एवं च चतुर्णां पदानाम् अन्वयेन वाक्यं भवति। व्यथः अभ्यासस्य संप्रसारणं स्यात् लिटि। व्यथ इति यो धातुः, तस्य धातोः लिटि लकारे यः द्वित्वे कृते सति पूर्वरूपम् अभ्यासः, तस्य अभ्यासस्य संप्रसारणादेशो भवति। अवगतः अर्थः? लिटि लकारे व्यथ धातोः अभ्यासस्य संप्रसारणं भवति। संप्रसारणं नाम यणः स्थाने एक आदेशः, एक यणः संप्रसारणम्। तेन संप्रसारणे कृते रूपं भवति लिटि लकारे विव्यथे। व्यथ धातोः परोक्ष लिट् इति लिटि, लिटः स्थाने आत्मने पदे प्रथम पुरुषैक वचने तादेशे, तस्य स्थाने एषादेशे अनुबंध लोपे व्यथ ए इत्यत्र व्यथ धातोर द्वित्वे व्यथ व्यथ ए इति। पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे हलादिशेषे प्राप्ते, हलादिशेषः इति सूत्रेण तम हलादिशेषं बाधित्वा संप्रसारणं तदाश्रयं च कार्यं बलवत् इति परिभाषया हलादिशेषं प्राप्तं बाधित्वा बलवत्वात् पूर्वं संप्रसारणं भवति। अनेन सूत्रेण व्यथो लिटि। तदेव उक्तम्। यह हलादिशेषेण निवृत्तिः, हलादिशेषापवादः, हलादिशेषापवादः, इदं संप्रसारणम् अपवादः वर्तते हलादिशेषस्य। तत्र हेतुः उक्तः संप्रसारणं तदाश्रयं च कार्यं बलवत्। संप्रसारणस्य बलवत्वात् किं भवति? हलादिशेषं बाधित्वा पूर्वं संप्रसारणं भवति। संप्रसारणं कस्य भवति? व्यथ इत्यत्र द्वौ यणौ स्तः, वकारः अपि यण् वर्तते, यकारः अपि यण् वर्तते। कस्य यकारस्य यणः संप्रसारणं स्यात्? तत्र न संप्रसारणे संप्रसारणम् इति निषेधवचनेन विज्ञायते यत् परस्य यणः पूर्वं संप्रसारणं भवति। परस्य यणः स्थाने पूर्वं संप्रसारणे कृते सति पूर्वस्यापि यणः प्राप्तस्य संप्रसारणस्य निषेधः न संप्रसारणे संप्रसारणम् इति सूत्रेण भवितुम् अर्हति। अवगम्यते? यदि पूर्वस्य यणः पूर्वं संप्रसारणं स्यात्
तदा तु परस्यापि यणः संप्रसारणं भवेत्। तदा न संप्रसारणे संप्रसारणम् इति निषेधवचनं व्यर्थं जायेत। वचनम् अस्ति तेन ज्ञाप्यते यत् परस्य यणः पूर्वं संप्रसारणं भवति। तस्मिन् संप्रसारणे परे सति पूर्वस्य यणः स्थाने संप्रसारणे प्राप्ते तस्य संप्रसारणस्य निषेधो भवति, न संप्रसारणे संप्रसारणम् इति सूत्रेण। अतएव व्यथ इत्यत्र यः परो यण वर्तते यकारः तस्य यकारस्य स्थाने संप्रसारणे इकारे कृते व इ अ थ इति रूपम् इकारस्य अकारस्य च द्वयोः स्थाने संप्रसारणाच्च इति पूर्वरूपे किं रूपं जातं विथ व इ थ विथ। इदानीम् हलादिः शेषो भवति। हलादिशेषेण किं भवति थकारस्य निवृत्तिर्भवति, थकारस्य लोपो भवति। तदेव उक्तं थस्य हलादिशेषेण निवृत्तिः। पूर्वं संप्रसारणे कृते व्यथ इत्यस्य विथ इति रूपं जातं पूर्वरूपादनन्तरं तदनन्तरं हलादिशेषः इति सूत्रम् अपि प्रवर्तते। तेन थकारस्य लोपो भवति। अतः अभ्यासे किम् अवशिष्टं वि उत्तरखण्डे व्यथ वि व्यथ इति रूपं जातं। तत्र प्रत्ययाः योजनीयाः। तर्हि रूपाणि भवन्ति विव्यथे विव्यथाते विव्यथिरे विव्यथिषे विव्यथाथे विव्यथिध्वे विव्यथे विव्यथिवहे विव्यथिमहे। लुटि व्यथिता लिटि व्यथिष्यते लोटि व्यथताम लङि अव्यथत विधिलिंगि व्यथेत आशीर्लिंगि व्यथिशिष्ट लुङि अव्यथिष्ट लृङि अव्यथिष्यत। एवं च व्यथ धातोः रूपाणि जातानि। अग्रे वर्तते प्रथ धातु। प्रथ प्रख्याने प्रख्याने प्रख्यातौ प्रसिद्धौ अर्थे अयं धातुः अस्ति। अस्य रूपाणि लटि प्रथते लिटि पप्रथे लुटि प्रथिता लिटि प्रथिष्यते लोटि प्रथतां लङि अप्रथत विधिलिंगि प्रथेत आशीर्लिंगि प्रथिशिष्ट लुङि अप्रथिष्ट दृङि अप्रथिष्यत। ततः प्रस विस्तारे रूपाणि क्रमशः तेषु तेषु लकारेषु प्रसते पप्रसे प्रसिता प्रशिष्यते प्रसताम् अप्रसत प्रसेत प्रशिशिष्ट अप्रशिष्ट अप्रशिष्यत। मृद मर्दने वर्तते। क्वचित् ग्रन्थे मृद मर्दने इति वर्तते। भवतां पुस्तकेषु मृदमर्दने अस्ति। तर्हि असेव रूपं वक्तव्यं। मृदते मम्रदे मृदिता मृदिष्यते मृदताम् अमृदत मृदेत मृदिशिष्ट अमृदिष्ट अमृदिष्यत। स्खद स्खदने स्खदनं किं स्खदनं विद्रावणं विद्रावणम् अर्थात् द्रवीकरणं कठिनस्य वस्तुनः यथा सुवर्णादि धातोः अग्नितापेन विद्रावणं भवति। हिंदी भाषायां पिघलाना अग्नौ तापेन सुवर्णादिकं विद्राव्यते। तस्मिन् अर्थे अयं धातुः। रूपाणि स्खदते च स्खदे स्खदिता स्खदिष्यते स्खदताम् अस्खदत स्खदेत स्खदिशिष्ट अस्खदिष्ट अस्खदिष्यत। भवतु अत्रैव पाठविरामः। ओम शांति शांति शांति।